नीलाचलनिवासाय नित्याय परमात्मने बलभद्रसुभद्राभ्यां जगन्नाथाय ते नमः। सर्वेभ्यो नमो नमः। अहमस्मि बलरामः। अहं केन्द्रीय संस्कृत विश्वविद्यालये श्री महाराजा रणवीर सिंह परिसरे शिक्षाशास्त्र विद्याशाखायां द्वितीयवर्षस्य छात्र अध्यापकः अस्मि। सम्प्रति अस्माकं केन्द्रीय संस्कृत विश्वविद्यालये शिक्षाशास्त्र विद्याशाखायाः यत्किमपि पाठ्यक्रमः वर्तते तत्र मूल्यशिक्षा इति विषये अहं किञ्चित् वक्तुम् इच्छामि। इदानीं मम विषयः अस्ति मानव अधिकारविषये राजा राममोहन राय महोदयस्य विचारः। राजा राममोहन राय आधुनिकभारतस्य जनकः, भारतीय पुनर्जागरणस्य अग्रदूतः च इति कथ्यते। मानवाधिकारविषये तस्य विचाराः तस्य कालात् अतीव अग्रगामिनः आसन्। तत्रैव मुख्यबिन्दुः अस्ति। तेषां बिन्दुविषये इदानीम् अहं चर्चां करोमि। प्रथमबिन्दुः आसीत् धार्मिकस्वतन्त्रायां तार्किक अधिकारश्च। इत्यस्मिन् अन्तर्गते प्रथमं बिन्दुः अस्ति मूर्तिपूजायाः कर्मकाण्डस्य च विरोधः। तेन उक्तं यत् प्रत्येकमनुष्यस्य स्वबुद्धयाः विवेकेन च ईश्वरः उपासनायाः अधिकारः अस्ति। धर्मणां पाखण्डस्य आरोपणं मानवाधिकारस्य हननम् एव। द्वितीयं बिन्दुः अस्ति एकेश्वरवादस्य समर्थनं। ब्रह्मसमाजस्य स्थापना 1828 तमे वर्षे कृता। उद्देश्यं धर्म अंधविश्वासं दूरीकरणं कृत्य सर्वेभ्यः समानरूपेण एकस्य ब्रह्मणः उपासनायाः अधिकारः। ग्रन्थः तुहफात उल मुबाहिदीन इति ग्रन्थे सः सर्वधर्माणां मूलेः एकतां प्रतिपादितवान्। द्वितीयं बिन्दुः अस्ति स्त्री अधिकाराः लैङ्गिकसमानताः च। सतीप्रथा उन्मूलनं। तान् स्त्रीहत्या इति उक्त्वा विरोधं कृतवान्। 1829 तमे वर्षे लॉर्ड विलियम बेंटिक महोदयेन सह नियमं कारयित्वा सतीप्रथा निषिद्धाम् अकारयत्। तस्य तर्कः आसीत् जीवनाधिकारः एव मौलिकतमः मानवाधिकारः अस्ति। बालविवाहस्य विरोधः। अल्पवयसि विवाहं बालिकानां शारीरिक मानसिक विकास अधिकारस्य हननं मन्यते स्म। विधवा पुनर्विवाहस्य समर्थनं। तेषां मतमस्ति विधवानाम् अपि सम्मानेन जीवितुं पुनर्विवाहस्य च अधिकारः भवेत्। स्त्रीशिक्षायाः स्त्रियाः समाप्तिः न व्यक्तिः इति अवगन्तव्यः। बालिकानां शिक्षायै अभियानं चालितवान् इति। नमो नमः।